कार्यक्रम के चरम प्रभाग में इसकी प्रतीक्षा रही है। एतत् संदर्भे एव अस्माकम् अत्र सत्राध्यक्षाः भवन्ति डॉक्टर सुनील के.एस. महाभागाः। अत्र साक्षादेव तेषाम् अत्र उद्बोधनं भवेत् इति एव अस्माकम् अभीप्सितरूपे वर्तते। अतो डॉक्टर सुनील के.एस. महाभागाः। श्रूयते वा? श्रूयते वा? योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वकादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। भवति यदनुभावात् एडमुकोऽपि वाग्मी जडमतिरपि जन्तुर्जायते प्राज्ञमौलिः सकलवचनचेतो देवता भारती सा मम वचसि निधत्तां सन्निधिं मानसे च। तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्। श्रीगुरुभ्यो नमः। परमगुरुभ्यो नमः। नमः सदसे सदसस्पतये। अत्र उपस्थितेभ्यः विद्वद्वरेभ्यः तत्रादौ सश्रद्धया भक्त्या च प्रणिपत्य केवलं 5 वा 10 निमेषेषु अहं मम वचांसि अथवा वाग्व्यापारैः मया विरम्यते। समग्रे विश्वे भारतस्य कीर्तिः आध्यात्मिकक्षेत्रसम्बद्धतया वर्तते इति विदन्त्येव मनीषिणः। आध्यात्मिकक्षेत्रे भारतं समग्रस्यापि विश्वस्य गुरुस्थाने वर्तते इति तु नात्र अतिशयोक्तिः। भारतस्य आध्यात्मिकं तत्त्वं वेदप्रतिपाद्यं स च वेदः वेदोऽखिलो धर्ममूलम् इति यथा मनुना उक्तं तदेव स्मार्यते। एवमेव प्रवृत्तिलक्षणो धर्मः निवृत्तिश्च विभाषितः इति महाभारतस्य शान्तिपर्वणि यदुक्तं तदेव अत्र अस्माभिः सदा स्मरणीयम्। प्रवृत्तिनिवृत्त्युभयात्मकधर्मस्य प्रतिपादकत्वात् वेद एव शास्त्रशब्देन अभिधीयते। तदेव उक्तं प्रवृत्तिर्वा निवृत्तिर्वा नित्येन कृतकेन वा पुंसां येनोपदिश्येत तच्छास्त्रमभिधीयते इति। वेदमाश्रित्य वेदोक्ततत्त्वप्रतिपादनाय प्रवृत्तानि न एकविधानि दर्शनानि। वेदार्थमेव सुलभतया निरूपणार्थं सन्ति स्मृतयः। वेदार्थपरिपोषणाय इतिहासपुराणादीनि च आरब्धानि। सर्वेषां येषां लक्ष्यम् एकमेव, तच्च धर्मार्थकाममोक्षाख्य चतुर्विध पुरुषार्थतत्त्वसाधनप्रतिपादनमेव। अतएव वेदबोधित तत्त्वप्रतिपादकानि दर्शनानि आस्तिकदर्शनानि इति प्रसिद्धानि सन्ति। तदितराणि नास्तिकदर्शनानि इति तत्र भवन्तः जानन्त्येव। शास्त्रं सुचिन्तितमथो परिचिन्तनीयम् इति आचार्यभर्तृहरिप्रोक्ता अभियुक्तिः शास्त्रस्य निरन्तर अनुशीलने पौनःपुन्यान्वेषणे च अस्मान् प्रचोदयति इति धिया अद्य आयोजितायां संगोष्ठ्यां मैथिलीयशास्त्रपरम्परा इति विषयमधिकृत्य या संगोष्ठी अद्य प्रचलन्ती अस्ति, तत्र नैके विद्वांसः विचारान् स्वीयविचारान् ते
अत्र मण्डितवन्तः सन्ति। संक्षेपरूपेण अथवा हंसक्षीरन्यायेन किञ्चिदत्र विवरणं कर्तुमहमीष्टे। तत्रादौ तावत् श्रीभरतमहाभागेन मैथिली संस्कृतयोः विषये समीचीनतया ते स्वविषयम् अत्र तत्र मण्डनं कृतवन्तः। पश्यन्तु, तत्र आदिमः विषयप्रस्तोतारः श्रीभरतमहाभागाः। भरतस्य मैथिल्याः तथा संगोष्ठ्याः सम्बन्धः यः अस्ति स तु वर्णनातीतः। यतोहि भरतेनैव तत्र वाल्मीकिरामायणे रामायणस्य श्रीरामस्य तथा मैथिल्याः च किं वैशिष्ट्यं तत्र अवगन्तुं वयं प्रभवामः। स च मैथिली भाषायां विद्यमानग्रन्थेषु उक्तभक्तिविचारान्ते मण्डितवन्तः। भक्तिबन्धनवशः प्रीतोस्तु कृष्णप्रभुः इति काचन उक्तिः तत्र दरीदृश्यते गैर्वाण्यां। भगवतः प्रसादनं केवलं भक्त्या एव साध्यते। अतः भक्तिविषयम् अधिकृत्य तत्र श्री जयवन्तमिश्रमहाभागस्य या कृतिः अस्ति, कृतौ भक्तिविषये एवमेव राष्ट्रस्य विषये समीचीनतया ते स्वविषयं तत्र मण्डितवन्तः। तेषां कृते हार्दानि अभिनन्दनानि। अपि च तत्र द्वितीयः श्री अरविन्दलोचन महाभागाः ते मैथिली संस्कृतयोः सम्बन्धं बहु रमणीयतया ते विषयप्रस्तावनं ते कृतवन्तः। विशिष्य परम्परायाः तथा संस्काराणाम् उल्लेखः कथं तत्र मैथिलीभाषासु तत्र अनुस्यूततया स्यन्दमाना सन्ति इति ते समीचीनतया प्रतिपादितवन्तः। अपि च न्यायशास्त्रस्य तथा संस्कृत मैथिल्योः तत्र सम्बन्धः कथं वर्तते इति विषयमधिकृत्यापि ते समीचीनतया ते प्रतिपादितवन्तः। तेषां कृते अभिनन्दनानि। अपि च तत्र प्रोफेसर् मदन झा महाभागाः तत्र आदावेव ते कथितवन्तः पण्डितभूमिः इति। तदङ्गीकरणीयमेव। यतोहि अद्यापि सदानन्द झा प्रभृतयः विद्वांसः तत्र संस्कृतभाषाविषये अपि च शास्त्रेषु ये च तत्र रताः सन्ति तेषां कृते अध्ययने अध्यापने च ते नितराम् उत्सुकाः सन्ति। अतः तेषां किं ब्रह्मचर्याश्रमं यदा वयं तद्विषये शृणुमः तदा सुप्रसिद्धा भणितिः काचित् मम मनसि एवमेव किं नरीनर्ति। विजृम्भते वेदसरस्वतीमयं विजृम्भते वेदसरस्वतीमयम् इति कर्णः तत्र परशुरामस्य आश्रमवर्णनविषये सः कथयति। विजृम्भते वेदसरस्वतीमयं तपोवनं निर्मलकर्मशोभितं विनीतशिष्यैः अपनीतकल्मषैः अधिष्ठितं विश्वगुणाभिरञ्जितम् इति। तदेव अत्र लगमा परिसरे विद्यमान ब्रह्मचर्याश्रमविषये यदा बिपिन् झा महोदयाः कथितवन्तः तदा अपि च तत्रत्य छात्राः कथं ते अद्यापि परम्पराक्रमेण ते कथम् अध्ययनं कुर्वन्ति इत्यादि विषयं यदा अहम् अशृण्वं तदा मत्कृते श्लोकम् एतत् तत्र स्मारितम्। एवमेव
प्रोफेसर् मदन् झा महाभागः, एवमेव रमेशचन्द्र नैनिवाल् महाभागाः उत्तराखण्डतः आगत्य ते मिथिलायाः संस्कृतनाटककाराः, मिथिलाभाषायां विद्यमानसंस्कृतनाटककाराः के तेषां विषये अपि च विशिष्य तत्र नाथपरम्परा विषये ते कथितवन्तः। अनन्तरं दीपिका महाभागा तत्र सा अपि समीचीनतया स्वविषयं तत्र उदरीकृत्य, अनन्तरं नारायणदत्तमिश्रमहाभागः गोकुलनाथमहोदयस्य कृतिविषये ते समीचीनतया कथितवन्तः। एवमेव डाक्टर् आरती महाभागा अपि च अस्माकं डाक्टर् बिपिन् झा महोदयः स तु आर्टिफिशियल् इण्टेलिजेन्स् मध्ये समीचीनतया किं संशोधनं ते कृतवन्तः सन्ति। अतः तेषां विषये तत्र विशिष्य किमपि कथयितुं तत्र विषयः नास्ति। तत्र विशिष्य मैथिली भाषायां मैथिली परम्परा एवमस्ति। तत्र विदेहः मिथिलायाः नायकः इति जानन्ति एव तत्र भवन्तः सन्तः महान्तः। विदेहः इति कथं तस्य नाम, केन प्रदत्तं जनकस्य विदेहः इति यदि वयं पश्यामः, तत्र असमाप्ते ततो यज्ञे वसिष्ठश्चागमाद्दिवः तं दृष्ट्वा कुपितः प्राह प्रत्याख्यातोऽस्मि पार्थिव, यस्मात् तस्मात् शपेयं त्वां विदेहस्त्वं भविष्यसि इति वह्निपुराणे विदेहराजस्य वैशिष्ट्यं, विदेहस्य तथा विदेहराजस्य तत्र किं महत्त्वं वयं पश्यामः वह्निपुराणे। एतदेव कथयति जनकमहाराजः न केवलं केवलं तत्र व्यवहर्तुमेव सः जनकः नासीत्, परन्तु गीतास्वपि श्रीकृष्णः तत्र अस्मान् स्मारयति, कर्मणेव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि इति। तत्र तृतीय अध्याये 20 श्लोके श्रीकृष्णः अस्मान् स्मारयति कर्मणेव हि संसिद्धिः आस्थिता जनकादयः इति। अर्थात् जनकमहाराजः तत्र कर्मणेव सः सिद्धिम् अवाप्नुयात्। अतः अस्मान् प्रेरयति मिथिलास्थ जनकः। एवमेव मिथिलापरम्परासु ये च विद्वांसः तत्र समागताः सन्ति, ते सर्वेपि ज्ञानकर्मणोः अथवा ज्ञानपरम्पराविषये ते योगदानं बहुशः कृतवन्तः सन्ति। अतः तेषां कृते भूयशः तत्र प्रणामाञ्जलिं वयं प्रत्यर्प्य, तत्र अन्ते अत्र ये च विद्वांसः समागत्य स्वीयविषयं तत्र प्रकटितवन्तः, तेषां कृते भूयशः हार्दानि अभिनन्दनानि प्रत्यर्प्य पुनरेकवारं, यतोहि अहमपि पृष्ठदशात्मकं तत्र विषयं तत्र सङ्कलितमासीत्, परन्तु इदानीं वक्तुं समयावकाशः नास्ति। अतः बिपिन् महोदयं प्रति अहं प्रेषयिष्यामि। कार्तज्ञमपि अहं संसूचये, यतोहि एतस्मादेव कारणात् अहं मिथिलासम्बद्धग्रन्थान् तत्र द्रष्टुम् अहं शक्तः आसम्। अतः तेषां कृते, आयोजकानां कृतेपि भूयशः प्रणामाञ्जलिं तत्र वितीर्य मम व्याग्व्यापारात् अहं विरमामि। धन्यवादाः, नमांसि। बहुशः धन्यवादाः। भवन्तः तत्र विशिष्टकर्मणि तत्र व्यापृताः सन्ति।
इति जानन्नपि अस्माभिः निवेदनं कृतं। तत् तत् अङ्गीकृत्य भवन्तः अत्र आरम्भतः अन्तकालपर्यन्तं, सम्पूर्तिपर्यन्तं भवन्तः अत्र सन्ति इति महान् सन्तोषः।